क्षत्राय वायः प्रजाभ्यः बृहस्पतिस्त्वा प्रजापतये ज्योतिष्पतीञ्जहोतो यस्यास्ते हरितो गर्भोऽथो योनिर्हिरण्ययी अङ्गान्यः कृता यस्सीताम् देवैः समजीगमम् आवर्तनवर्तयनि निवर्तनवर्तयेन्द्रनर्तबुधा भूम्याश्चतस्रः प्रतिशस्ताभिरावर्तया पुनः विजयभिरद्विदघरीम् वियोनिम् विगभीन्यौ सूर्यो देवो देवः सौर्यः सौर्यो देवादिविषद्भ्यो देवः सौर्यः सौर्यो देवादिविषद्भ्यः देवो देवोदिविषद्भ्यो धाता धातादिविषद्भ्यो देवो देवोदिविषद्भ्यो धाता धातादिविषद्भ्यो धाता क्षत्राय क्षत्राय धातादिविषद्भ्यो धाता क्षत्राय धाता क्षत्राय क्षत्राय धाता धाता क्षत्राय वायुर्वायोः क्षत्राय धाता धाता क्षत्राय वायुः क्षत्राय वायुर्वायुः क्षत्राय क्षत्राय वायुः प्रजाभ्यः वायुः क्षत्राय क्षत्राय वायुः प्रजाभ्यः प्रजाभ्यो वायुर्वायुः प्रजाभ्यः प्रजाभ्यैति प्रजाभ्यः बृहस्पतिस्त्वा प्रजापतये प्रजापतये त्वा बृहस्पतिर्बृहस्पतिस्त्वा प्रजापतये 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 त्वा त्वा प्रजापतये ज्योतिष्पदे ज्योतिष्पदे प्रजापतये त्वा त्वा प्रजापतये ज्योतिष्पदे प्रजापतये ज्योतिष्पदीम् ज्योतिष्पदीम् प्रजापतये प्रजापतये ज्योतिष्पदीम् जहोतु जहोतु ज्योतिष्पदीम् प्रजापतये प्रजापतये ज्योतिष्पदीम् जहोतु प्रजापतयनिति प्रजापतये ज्योतिष्पदीम् जहोतु जहोतु ज्योतिष्पदीम् ज्योतिष्पदीम् जहोतु जहोतु यस्यास्ते ते यस्यास्ते हरितो हरितस्ते यस्यास्ते हरितः हरितो हरितस्ते ते हरितो गर्भो गर्भो हरितस्ते ते हरितो गर्भः हरितो गर्भो हरितो हरितो गर्भोऽथो अथो गर्भो हरितो हरितो गर्भोऽथो गर्भोऽथो अथो गर्भो गर्भोऽथो योनिरथो गर्भो गर्भोऽथो योनिः अथो योनिरथो अथो योनिर्हिरण्ययी हिरण्ययी योनिरथो अथो योनिर्हिरण्ययी अथो यज्ञरथो योनिर्हिरण्ययी हिरण्ययी योनिर्हिरण्ययी हिरण्ययीति हिरण्ययी कृता कृताङ्गान्यङ्गान्यकृताय श्रेयस्याकृताङ्गान्यङ्गान्यकृताय कृताय श्रेयस्याकृताय सीतान्ताय सीतान्ताय श्रेयस्सीतान् देवैर्देवैस्ताय श्रेयस्सीतान् देवैर्देवैस्तान्तान् देवैः सकं सन् देवैस्तान्तान् देवैः सम् देवैः सकं सन् देवैर्देवैः समजीगममजीगमगुं सन् देवैर्देवैः समजीगमम् समजीगममजीगमगुं सकं समजीगमम् अजीगममित्यजीगमम् वर्तय वर्तय वर्तन वर्तय Om
पुनः पुनर्वर्तया वर्तया पुनः पुनर्वर्तय वर्तया पुनः हरिणि पुनः देवि विदे भिनद्मि भिनद्मि देवि विदे भिनद्मि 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 दे दे भिनद्मि घरीं तघरीं भिनद्मि दे दे भिनद्मि तघरीं तघरीं भिनद्मि भिनद्मि तघरीं विविध घरीं भिनद्मि भिनद्मि तघरीं घरीं विविध घरीं तघरीं वियाणि याणिं विविध घरीं तघरीं वियाणिं वियाणि याणिं विवियाणिं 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 वियाणिं विवियाणि याणिं विगभीन्यौ गभीन्यौ वियाणि याणिं विगभीन्यौ गभीन्यौ गभीन्यौ विविगभीन्यौ गभीन्या विविगभीन्यौ मातरं मातरं विवि मातरं च मातरं विवि मातरं च